तृतीय स्कंदः अथ पंचदशोऽध्यायः 15th chapter from sloka 1. मैत्रेय उवाच प्राजापत्यं तु तत्तेजः परतेजोहनं दितिः दधार वर्षाणि शतं शङ्कमानासुरार्दनात् लोके तेन हता लोके लोकपाला हतौजसः न्यवेदयन् विश्वसृजे ध्वान्तव्यतिकरं दिशाम् देवा ऊचुः तमयेतद्विभो वेद संविघ्नाय द्वयं वृषम् न हि अव्यक्तं भगवतः कालेन स्पृष्टवर्त्मनः देवदेव जगद्धातः लोकनाथ शिखामणि परेषाम् अपरेषां त्वं भूतानाम् असि भाववित् नमो विज्ञानवीर्याय माययेदम् उपेयुषी गृहीत गुणभेदाय नमस्ते अव्यक्तयोनये नमस्ते
यत्त्वानन्येन भावेन भावयन्त्यात्मभावनम् आत्मनि प्रोतभुवनं परं सदसदात्मकम् एत्वानन्येन भावेन भावयन्त्यात्मभावनम् आत्मनि प्रोतभुवनं परं सदसदात्मकम् तेषां सुपक्वयोगानां चितश्वासेन्द्रियात्मनाम् लब्धयुष्मत्प्रसादानां न कुतश्चित् पराभवः यस्य वाचाः प्रजा सर्वा गावस्तन्त्येव यन्त्रिताः हरन्ति बलिमायत्तात् तस्मै मुख्याय ते नमः तत्त्वं विदत्स्व शम्भूमन् तमसा लुप्तकर्मणाम् अदभ्रदयया दृष्ट्या आपन्नानर्हसीक्षितुम् एष देवदितेर्गर्भ ओजः काश्यपमर्पितम् दिशस्तिमिरयन् सर्वा वर्धतेऽग्निरिवैधसी
मैत्रेय उवाच सप्रहस्य महाबाहो भगवान् शब्दगोचरः प्रत्याचष्टात्मभूर्देवान् प्रीणन् रुचिरया गिरा ब्रह्म उवाच मानसा मे सुतायुष्मत्पूर्वजा सनकादयः शेरुर्विहाय सा लोका लोकेषु विगतस्पृहाः स्पृहाः विसर्गम इरुक्के त एकदा भगवतः वैकुण्ठस्यामलात्मनः ययुर्वैकुण्ठनिलयं सर्वलोकनमस्कृतम् वसन्ति यत्र पुरुषाः सर्वे वैकुण्ठमूर्तयः ये निमित्तेन धर्मेण आराधयन् हरिम् यत्र चाद्यः पुमानास्ते भगवान् शब्दगोचरः तत्त्वं विष्टभ्य विरजन् स्वानाम्नो मृडयन् वृषः यत्र नैश्रेयसं नाम वनं कामदुघैर्द्रुमैः सर्वर्तु श्रीभिर्विभ्राजते कैवल्यमिव मूर्तिमत् कैवल्यमिव मूर्तिमत्
वैमानिका सललनाश्चरितानि यत्र गायन्ति लोकश्रमलक्षपणानि भर्तुः अन्तर्जलेनु विकसन् मधुमाधवीनाम् गन्धेन खण्डितधियोऽप्यनिलं क्षिपन्तः पारावतान्यभृतसारसचक्रवाकदात्यूह हंस शुकतित्तिरिबर्हिणां यः दात्यूह अंस शुकतित्तिरिबर्हिणां यः कोलाहलो विरमते चिरमात्रमुच्चैः भृङ्गाधिपे हरिकथानिव गायमाने मंदार कुंद कुरबोत्पल चंपकार्न पुन्नाग नाग बकुलांबुज पारिजाताः पुन्नाग नाग बकुलांबुज पारिजाताः गन्धेर्चिते तुलसिका भरणेन तस्याः यस्मिन् तपस्सु मनसो बहुमानयन्ति यत्सङ्कुलं हरिपदानतिमात्र दृष्टैः वैदूर्यमारकतहे ममये विमानैः
एषा बृहत्कटितटास्मितशोभिमुख्यः कृष्णात्मनां नरज आददुरत्स्मयाद्यैः श्री हरये नमः।